ओम श्री गुरुभ्यो नमः हरिः ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वेस्मारं भगारेषु त्रयस्त्रिभुवनेश्वराः देवार्धि सम्पूर्णां सिद्धि वन्दे सारजनार्दनः वेदः शिव शिवो वेदो वेदध्यायि सदा शिव तस्मात् नित्यप्रयुक्तेन वेद एव सदा पठेत् ओम हरिः ओम नो भद्राः क्रतावो यन्तो विश्वातो दवधासो अपरितास उदभिदः देवानो यथा सदामित ब्रोधे असन्नप्रायवो रक्षितारो दिवे दिवे देवानां भद्रासो मातर्रुजो यतां देवानाक्तोरातिरभिनो निवर्ततां देवानाको सख्यामुपासे देवा वयं देवान आयो